स्वस्तिर्वारुषेभ्यः ऊर्ध्वं जिगातु केशजिम् षण्णो हस्ते द्विपदे षञ्चतुष्पदे ॐ शतमानम् भवति शतायुष्यम् भवति शतेन्द्रिय आयुष्येन्द्रिये प्रतिष्ठते परमात्मनाय नमः ओम सोम सूर्याग्नि लोहिताय नमः ओम मनुष्याय नमः ओम यज्ञमय नमः ओम सपताय नमः ओम देवाय नमः ओम महादेवाय यक्ष मंदिर बार ऐश्वर्या धर्म काम्य मोक्ष विश्वतो वृत्त्वा अत्यधिष्ठ दशां गुणम् पुरुष ये वेदकुं सर्वं यज्भूतं यश्च भव्यं उतान्वृता सेनानः यदन्ने विश्वतो वृत्त्वा अत्यधिष्ठदशां गुणम् पुरुष ये वेदकुं सर्वं यज्भूतं यश्च भव्यं उतान्वृता त्वस्य सेनानः यदन्ने करोति ఇదిగా పడుతుంది అండి సార్ సుమారు జన అల్లి ఇద్దరు ఆచరిస్తున్నారు.